ராதே கிருஷ்ணா ஓம் ஸ்ரீ சரணம் நமஸ்காரம் நாராயணியில் இன்னைக்கு அறுபத்தி ஏழாவது தசகம் படிக்கலான் இருக்கேன் கிரீடை ஒன்றாவது ஸ்லோகத்துக்கு போகலாமா ஹரே நமஹ ஓம் ஸ்ரீ குருவாயிரப்பாச்சரணம் பரானந்த ரசாத்மகேன

त्वया भोगलीलाः असीमानन्दवरं प्रपन्नाः महात्मापुर्मदमम्बुजाक्ष्यः रण्डावद् श्लोकम् निलीयते सोमयि मय्यमायौ रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितोभूः निलीयते सोमयिमयमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वा खलिताभिमानाः निरीक्ष्य गोविन्द तिरोहितो भूः मून् श्लोकम् प्राधाभिधान्तावद जाद कर्मा अतिप्रियां गोपवधू मुरारे भवानुपादाय गतो विदूरम् तया सह विहारकारी राधा तावद जादगर्वा अतिप्रिया गोपवधूमुरारे भवानुपादाय गतो विदूरम् तया सह स्वैर विहारकारी नलोकम तिरोहिते समं समेथा कमलायताक्ष्य वने वने त्वां परिमार्गयन्त्यः विषाद मापुर्भगवन्नपार तिरोहिते त्वयि जाततापाः समं समेथा कमलाय ताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपार ऐन्दवद् श्लोकम् हाचूत हा चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादि तास्वत्प्रवनाविलेपुः हाचूत हा चम्पककर्णिकार मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादितास्वत्प्रवनाविलेपुः आरावद् श्लोकम् निरीक्षितोऽयं सखि पङ्गजाक्षः पुरो मेत्या त्वां भावना चक्षुषि वीक्षकाचितापं सखीनां द्विकुणीचकार निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो मेत्या त्वाम भावना चक्षुशिवीक्षका चे तापम सखिनां द्विगुनीच कारम 7व यमुना तटांते तवानु चक्रु खिला चेष्टितानि

विचित्य भूयोपि तथैव मानाक् त्वया व्युक्तां दतृशुच्चराधाम् एतावदि श्लोकम् ततः समं ता विपिने समन्ता तमोऽवतारा वधिमार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते पृषं विलेपुश्च जगुर्गुनांस्ते तथ समंता विपिने समन्ता तमोवतारा वधिमाधयन्त्यः पुनर्विमिश्रा यमुना तटान्ते वृषं विलेपुश्च जगुर्गुणां स्ते ओन्पदावद् श्लोकं तथा व्यथासङ्कुलमानसाना व्रजाङ्गनानां करुणैकसिन्धु जगत्त्रयीमोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासि तथा व्यथासङ्कुलमानसाना व्रजाङ्गनानां करुणैकसिन्धो मोहन, मोहनात्मा त्वं प्रादुरासी मन्दहासी पतावद् श्लोकं सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यसहसा तदानीं किं किं न चक्रुप्रमदाति बारात् स त्वङ्गदात्पालय मारुतेश सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यसहसा तदानीं किं किं न पालय मारुतेश இந்த தசகத்தில் பத்து ஸ்லோகங்கள் படித்து முடிச்சுட்டு எல்லாரும் ஆற்றுல ஒரு தடவை சொல்லி பாருங்கோ ஹரியே நமஹ ஓம் ஸ்ரீ சரணம் ராதே கிருஷ்ணா ஓம் ஸ்ரீ சரணம் நமஸ்காரம்